वासुदेवाय। सप्तमस्कन्धः अथ द्वादशोऽध्यायः। नारद उवाच, ब्रह्मचारी गुरुकुले वसन्तान्तो गुरोर्हितम् आचरन् दासवन्नीचो गुरौ सुदृढसौहृदः। सायं प्रातरुपासीत गुरुवग्न्यर्कसुरोत्तमान्, उभे सन्धे च यतवाग् जपन् ब्रह्मसमाहितः। छन्दांस्य धीयीत गुरो राहूतश्चेत् सुयन्त्रितः, उपक्रमे वसाने च चरणौ शिरसा नमेत्। मेखलाजिनवासांसि जटादण्डकमण्डलून्, बिभ्रियादुपवीतं च दर्भपाणिर्यथोदितम्। सायं प्रातश्चरेद्भैक्षं गुरवे तन्निवेदयेत्। भुञ्जीत यद्यनुज्ञातो नो चेदुपवसेत् क्वचित्। सुशीलोमितभुग्दक्षः श्रद्दधानो जितेन्द्रियः। यावदर्थव्यवहरेत् स्त्रीषु स्त्रीनिर्जितेषु च। वर्जयेत् प्रमदागाथा मगृहस्थो बृहद्व्रतः। इन्द्रियाणि प्रमाथीनि हरन्त्यपि यतेर्मनः। केशप्रसाधनोन्मर्दस्नपनाभ्यञ्जनादिकम् गुरुस्त्रीभिर्युवतिभिः कारयेन्नात्मनो युवा। नन्वग्निः प्रमदा नाम घृतकुम्भसमः पुमान्, सुतामपि रहो जहिया दन्यदायावदर्थकृत्। कल्पयित्वात्मना याव दाभासमिदमीश्वरः, द्वैतं तावन्न विरमेत् ततो ह्यस्य विपर्ययः। एतत्सर्वं गृहस्थस्य समाम्नातं यतेरपि गुरुवृत्तिर्विकल्पेन गृहस्थस्यर्तुगामिनः। अञ्जनाभ्यञ्जनोन्मर्दस्त्र्यवलेखामिषं मधु, स्रग्गन्धलेपालङ्कारांस्त्यजेयुर्ये धृतव्रताः। उषित्वैवं गुरुकुले द्विजोधीत्यावबुध्य च त्रयींसाङ्गोपनिषदं यावदर्थं यथा बलं, दत्त्वा वरमनुज्ञातो गुरोः कामं यदीश्वरः। गृहं वनं वा प्रविशेत् प्रव्रजेत् तत्र वा वसेत्। अगनौ गुरावात्मनि च सर्वभूते स्वधोक्षजं, भूतैः स्वधामभिः पश्ये दप्रविष्टं प्रविष्टवत्। एवं विधो ब्रह्मचारी वानप्रस्थो यतिर्गृहि, चरन् विदित विज्ञानः परं ब्रह्माधिगच्छति। वानप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मतान्, यानातिष्ठन् मुनिर्गच्छे दृशिलोकमिहाञ्जसा। न कृष्टपच्यमश्नीया दकृष्टं चाप्यकालतः। अग्निपक्वमथामं वा अर्कपक्वमुताहरेत्। वन्यैश्च
चरुपुरोडासान निर्वपेत कालचोदितान लब्धे नवे नवे नाद्ये पुराणं तु परित्यजेत अग्न्यर्थमेव शरण मुटजं वाद्रिकंदरां श्रयेत हिमवायवग्नि वरसार्का तपसाट स्वयं केसरो मनखश्मश्रु मलानि जटिलो दधात् कमण्डलवजिने दण्ड वल्कलाग्निपरिच्छदान् चरेद्वने द्वादशाब्दा नष्टौ वा चतुरो मुनिः द्वावेकं वा यथा बुद्धिर्न विपद्येत कृच्छ्रतः यदा कल्पः स्वक्रियायां व्याधिभिर्जरयाथवा आन्वीक्षिक्यां वा विद्यायां कुर्यादनशनादिकम् आत्मन्यग्नीन् समारोप्य सन्न्यस्याहं ममात्मतां कारणे शून्यसेत् सम्यक् संघातं तु यथार्हतः खेखानि वायौ निःश्वासांस्तेजस्युष्माणमात्मवान् अप्स्वसृक्श्लेष्मपूयानि क्षितौ शेषं यथोद्भवं वाचमग्नौ स वक्तव्यामिन्द्रे शिल्पं करावपि पदानि गत्या वयसि रत्योपस्थं प्रजापतौ मृत्यौ पायुं विसर्गं च यथास्थानं विनिर्दिशेत् दिक्षुश्रोत्रं सनादेन स्पर्शमध्यात्मनि त्वचं रूपाणि चक्षुषा राजन् ज्योतिष्यभिनिवेशयेत् अप्सु प्रचेतसा जिह्वां घ्रेयैर्घ्राणं क्षितौ न्यसेत् मनो मनोरथैश्चन्द्रे बुद्धिं बोध्यैः कवौ परे कर्माण्यध्यात्मना रुद्रे यदहं ममता क्रिया सत्त्वेन चित्तं क्षेत्रज्ञे गुणैर्वैकारिकं परे अप्सुक्षितिमपो ज्योतिष्यदो वायौ नभस्य मुं कूटस्थे तच्च महति तदव्यक्ते क्षरे च तत् इत्यक्षरतयात्मानं चिन्मात्रमवशेषितं ज्ञात्वा द्वयोथ विरमेत् दग्धयोनिरिवानलः ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु।